तृतीयस्कन्धः अथैकोनत्रिंशोऽध्यायः 29th chapter from sloka 1. देवहूतिरुवाच लक्षणं महदादीनां प्रकृतेः पुरुषस्य च स्वरूपं लक्ष्यते मीशाम् येन तत्पारमार्थिकम् यथा सांख्येषु कथितम् यन्मूलं तत्प्रचक्षते भक्तियोगस्य मे मार्गम् ब्रूहि विस्तरशः प्रभो विरागो येन पुरुषः भगवन् सर्वतो भवेत् आचक्ष्व जीवलोकस्य विविधा मम संस्कृतिः कालस्य ईश्वररूपस्य परेषां च परस्य ते स्वरूपं बत कुर्वन्ति यद्धेतो कुशलं जनाः लोकस्य मिथ्याभिमतेरचक्षुषः स्थिरं प्रसुप्तस्य तमस्य नाश्रये श्रान्तस्य कर्मस्वनुविद्धया धिया त्वमाविरासि किल योगभास्करः मैत्रेय उवाच इति मातुर्वचस्लक्ष्मम् प्रतिनन्द्य महामुनिः
भाषे कुरु श्रेष्ठ प्रीतस्तां करुणार्जितः भगवानुवाच भक्तियोगो बहुविधो मार्गैर्भाविनि भाव्यते स्वभावगुणमार्गेण पुंसां भावो विभिद्यते अभिसन्धाय यो हिंसा दम्भं मात्सर्यमेव वा संरम्भी भिन्न दिग्भावम् मयि कुर्यात् स तामसः विषयान् अभिसन्धाय यश ऐश्वर्यमेव वा अर्चादामर्चयेद्यो माम् पृथग्भावः स राजसः कर्मनिर्हारमुद्दिश्य परस्मिन् वा तदर्पणम् यजेदष्टव्यमिति वा पृथग्भावस्य सात्विकः अद्गुणश्रुति मात्रेण मयि सर्वगुहाशये मनोगतिरविच्छिन्ना यथा गङ्गाम्भसोऽम्बुधम् लक्षणं भक्तियोग
निर्गुणस्य युदाहृतम् अहैतुक्यव्यवहिता या भक्तिः पुरुषोत्तमे सालोक्य शान्ति सामीप्य सारूप्यैकत्वमप्युत नीयमानं न गृह्णन्ति विना मत्सेवनं जनाः स एव भक्तियोगाख्य आत्यन्तिक उदाहृतः येनातिव्रज्य त्रिगुणम् मद्भावायोपपद्यते निषेविता निषेवितेनानिमित्तेन स्वधर्मेण महीयसा क्रिया योगेन शस्तेन नातिहिंस्त्रेण नित्यशः श्री हरये नमः।